Harihi Om Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Simple meaning of Dashakam 54, Sloka 8. The same manner, the cows also were revived very quickly. Seeing you in front, they gathered around you affectionately and shed joyful tears. தசகம் 54 ஸ்லோகம் 8இன் எளிய அர்த்தம். அதே விதமாக மாடுகளும் மிக விரைவாக உயிர் பெற்று எழுந்தன. உன்னை முன்னால் கண்டதும் அவர்கள் உன்னை அன்புடன் சூழ்ந்து கொண்டு கண்ணீரை பெருகவிட்டன. ஸ்ரீமன் நாராயணியம் தசகம் 54 ஸ்லோகா 8. गावः च एवं गावः च एवं गावश्चैवं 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 लब्धजीवाः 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 क्षणेन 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 गावश्चैवं लब्धजीवाः क्षणेन गावश्चैवं लब्धजीवाः क्षणेन गावश्चैवं लब्धजीवाः क्षणेन स्फीत आनन्दाः स्फीत आनन्दाः स्फीतानन्दाः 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 त्वां च दृष्ट्वा पुरस्तात् त्वां च दृष्ट्वा पुरस्तात् त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्राक् आववृः सर्वतः द्राक् आववृः सर्वतः द्रागाववृः सर्वतः द्रागाववृः सर्वतः द्रागाववृः सर्वतः हर्षबाष्पं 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 द्रागाववृः सर्वतो हर्षबाष्पं द्रागाववृः सर्वतो हर्षबाष्पं द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यः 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 मन्दम् उद्यन्निनादाः मन्दम् उद्यन्निनादाः मन्दमुद्यन्निनादाः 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 व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात्
द्रागाववृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः